ವಂಶವೃದ್ಧಿಕರ ದುರ್ಗಾ ಕವಚ ಕುಟುಂಬದ ಬೆಳವಣಿಗೆಯನ್ನು ರಕ್ಷಿಸುವ ದುರ್ಗೆಯ ಕವಚ ವಂಶವೃದ್ಧಿ ದುರ್ಗಾ ಕವಚದ ಪ್ರಯೋಜನಗಳು ಸಂತಾನ ಪ್ರಾಪ್ತಿ ಕುಟುಂಬದಲ್ಲಿ ನೆಮ್ಮದಿ ರೋಗ ರುಜಿನಿಗಳಿಂದ ಮುಕ್ತಿ ಮಾನಸಿಕ ಶಾಂತಿ ಮತ್ತು ಭಯ ದೂರ ಆಗುವುದು ಈ ಕವಚವನ್ನು ಪಠಿಸುವುದರಿಂದ ದಾಂಪತ್ಯದಲ್ಲಿನ ಕಲಹೆಗಳು ಕಡಿಮೆಯಾಗುತ್ತವೆ ಮತ್ತು ಮಂಗಳಕರ ಫಲಿತಾಂಶಗಳು ಲಭಿಸುತ್ತವೆ ವಂಶವೃದ್ಧಿಕರ ದುರ್ಗಾ ಕವಚ ಶನೈಶ್ಚರ ಉಚ ಭಗವಂದೇ ದೇವೇಶ್ವತ್ ಪ್ರಭೋ ವಂಶಾಖ್ಯಂ ಕವಚಂ ಬ್ರೂಹಿ ಮಹ್ಯಂ ನಘ यस्य प्रभावाद्देवेश वंशो वृद्धिर्हि जायते सूर्य उवाच शृणुपुत्रप्रवक्ष्यामि वंशाख्यम् कवचम् शुभम् गर्भरक्षा सधारुणाम् वन्ध्यापि लभते पुत्रम् काकवन्ध्या सुतैर्युता मृतवत्सा स स्यात् स्रव्गर्भा स्थि अपुष्पा प्रजा अपुष्पापुष्पिणी यारणाश्च सुसुख प्रभावतः भूत प्रेतादिजा बाधा या बाधा कलिदोषा ग्रहबाध दवाबाध बाधा शत्रुताचया भवन्ति सर्वास्ता कवचस्य प्रभावतः सर्वे रोगः विनश्यन्ति सर्वे बालग्रहाश्चये अथ कवचम् पूर्वे रक्षतु वाराहि चाग्नेयां माम्बिका स्वयं दक्षिणे चण्डिका रक्षेत् नैऋत्यां शववाहिनी वाराही पश्चिमे रक्षे वायव्यां च महेश्वरी उत्तरे वैष्णवी रक्षेत् ऐशान्यां सिंहवाहिनी ऊर्ध्वं तु शारदा रक्षे दधो रक्षतु पार्वती शिरो रक्षेन्मुखं रक्षतु भैरवी कण्ठं रक्षतु चामुण्डा हृदयम् रक्षताक्षिवा ईशानि च बुजौ रक्षेतु क्षिम् नाभिञ्च कालिका अपर्णाह्युदरं ना रक्षेत् कटिं बस्तिं शिवप्रिया ऊरू रक्षतु कौमारी जयाजानुद्वयं तथा गुल्फौ पादौ सदा रक्षेत् ब्रह्माणि परमेश्वरी सर्वाङ्गाणि सदा रक्षेत् दुर्गा दुर्गार्तिनाशिनी नमो देव्यै महादेव्यै दुर्गायै सततं नमः पुत्रसौख्यं देहि देहि गर्भरक्षां कुरुष्वनः मूलमन्त्रः ॐ ह्रीं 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 श्रीं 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 ऐं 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 महाकाली महालक्ष्मी महासरस्वतीरूपायै नवकोटिमूर्त्यै दुर्गायै नमः ॐ ह्रीं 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 दुर्गार्तिनाशिनीसन्तानसौख्यं देहि देहि वन्ध्यत्वम् मृतवत्सत्वं च हर हर गर्भरक्षां कुरु कुरु सकलां बादां कुलजां बाह्यजां कृताम् अकृतान् च नाशय नाशय सर्वगात्राणि रक्ष गर्भं पोषय पोषय सर्वोपद्रवं शोषय शोषय स्वाहा फलश्रुति अनेन कवचेनाङ्गं सप्तवाराभिमन्त्रितम् ऋतुस्नातजलं पीत्वा भवेत् गर्भवती ध्रुवं गर्भपातभये पीत्वा दृढगर्भा प्रजायते अनेन कवचेनाथ मार्जिताया निशागमे सर्वबाधा विनिर्मुक्ता गर्भिणी स्यान्न संशयः अनेन कवचेनेह ग्रन्थितं रक्तदोरकम् कटिदेशे धारयन्ती सुपुत्रसुखभागिनी असूतपुत्रमिन्द्राणां जयन्तं यत्प्रभावतः गुरूपद्विष्ठन्वंशाख्यं कवचं तदिदं सदा गुह्यात् गुह्यतरं चेदं न प्रकाश्यं हि सर्वतः पठनादस्य वंशच्छेदो न जायते इति वंशवृद्धिकरं दुर्गाकवचम्